अविनयमपनय विष्णो दमय मनः शमय विषय मृगतृष्णां भूतदयां विस्तारय तारय संसारसागरतः दिव्यधुनीमकरन्दे परिमलपरिभोगसच्चिदानन्दे श्रीपतिपदारविन्दे भवभयखेदच्छिदे वन्दे सत्यपि भेदापगमे नाथ तवाहन्न मामकीनस्त्वं सामुद्रो हि तरङ्गः क्वचन समुद्रो न तारङ्गः उद्धृतनगनगभिदनुज दनुजकुलामित्रमित्रशशिदृष्टे दृष्टे भवति प्रभवति न भवति किं भवतिरस्कारः मत्स्यादिभिरवतारैः अवतारवतावता सदा वसुधां परमेश्वर परिपाल्यो भवता भवतापभीतोऽहम् दामोदर गुणमन्दिर सुन्दर वदनारविन्द गोविन्द भवजलधिमथन मन्दर परमन्दरमपनय त्वं मे नारायण करुणामय शरणं करवाणि तावकौ चरणौ इति षट्पदी मदीये वदन सरोजे सदा वसतु।